हरिः ओम्। अथैतदप्यशक्तोऽसि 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 कर्तुं मद्योगमाश्रितः कर्तुं मद्योगमाश्रितः कर्तुं मद्योगमाश्रितः कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागम् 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 ततः कुरु यतात्मवान् ततः कुरु यतात्मवान् ततः कुरु यतात्मवान् ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् श्रेयो हि ज्ञानमभ्यासात् श्रेयो हि ज्ञानमभ्यासात् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ज्ञानाध्यानं विशिष्यते ज्ञानाध्यानं विशिष्यते ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः ध्यानात् कर्मफलत्यागः ध्यानात् कर्मफलत्यागः ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् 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 अद्वेष्टा सर्वभूतानाम् अद्वेष्टा सर्वभूतानाम् अद्वेष्टा सर्वभूतानाम् अद्वेष्टा सर्वभूतानाम् मैत्रः करुण एव च मैत्रः करुण एव च मैत्रः करुण एव च मैत्रः करुण एव च निर्ममो निरहङ्कारः निर्ममो निरहङ्कारः निर्ममो निरहङ्कारः निर्ममो निरहङ्कारः समदुःखसुखः क्षमी समदुःखसुखक्षमी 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 सन्तुष्टः सततं योगी सन्तुष्टः सततं योगी सन्तुष्टः सततं योगी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः यतात्मा दृढनिश्चयः यतात्मा दृढनिश्चयः यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः मय्यर्पितमनो बुद्धिः मय्यर्पितमनो बुद्धिः
मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः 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 यस्मान्नो द्विजते लोकः यस्मान्नो द्विजते लोकः यस्मान्नो द्विजते लोकः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः लोकान्नो द्विजते च यः लोकान्नो द्विजते च यः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः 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 मुक्तो यः स च मे प्रियः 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 अनपेक्षः शुचिर्दक्षः अनपेक्षः शुचिर्दक्षः अनपेक्षः शुचिर्दक्षः अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यथः उदासीनो गतव्यथः उदासीनो गतव्यथः उदासीनो गतव्यथः सर्वारम्भपरित्यागी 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 यो मद्भक्तः स मे प्रियः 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 यो न हृष्यति न द्वेष्टि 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 न शोचति न काङ्क्षति न शोचति न काङ्क्षति न शोचति न काङ्क्षति न शोचति न काङ्क्षति शुभाशुभपरित्यागी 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 भक्तिमान्यः स मे प्रियः भक्तिमान्यः स मे प्रियः भक्तिमान्यः स मे प्रियः भक्तिमान्यः स मे प्रियः समः शत्रौ च मित्रे च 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 तथा मानापमानयोः तथा मानापमानयोः तथा
तथा मानापमानयोः तथा मानापमानयोः शीतोष्णसुखदुःखेषु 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 समस्सङ्गविवर्जितः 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 तुल्यनिन्दास्तुतिर्मौनी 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 सन्तुष्टो येन केनचित् सन्तुष्टो येन केनचित् सन्तुष्टो येन केनचित् सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः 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 भक्तिमान् मे प्रियो नरः भक्तिमान् मे प्रियो नरः भक्तिमान् मे प्रियो नरः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदम् ये तु धर्म्यामृतमिदम् ये तु धर्म्यामृतमिदम् ये तु धर्म्यामृतमिदम् यथोक्तं पर्युपासते यथोक्तं पर्युपासते यथोक्तं पर्युपासते यथोक्तं पर्युपासते श्रद्दधानामत्परमाः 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 भक्तास्तेतीव मे प्रियाः भक्तास्तेतीव मे प्रियाः भक्तास्तेतीव मे प्रियाः भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशः भक्तियोगो नाम द्वादशः हरिः ॐ हरिः ॐ अथैतदप्यशक्तोऽसि कर्तुम् मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च
निर्ममो निरहङ्कारः समदुःखसुखः क्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्दधाना मत्परमा भक्तास्तेतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम